भगवते वासुदेवाय। श्रीभगवानुवाच मयोदितेष्वहितस्वधर्मेषु मदाश्रयः वर्णाश्रमकुलाचारमकामात्मा समाचरेत् अन्वीक्षेत विशुद्धात्मा देहिनां विषयात्मनां गुणेषु तत्त्वध्यानेन सर्वारम्भविपर्ययम् सुप्तस्य विषयालोकोऽध्यायतो वा मनोरथः नानात्मकत्वाद्विफलस्तथा भेदात्मधेर्गुणैः निवृत्तं कर्म सेवेत प्रवृत्तं मत्परस्त्यजेत् जिज्ञासायां सम्प्रवृत्तो नाद्रिजेत् कर्मचोदनां यमानभीक्ष्णं सेवेत नियमान् मत्परः क्वचित् मदभिज्ञं गुरुं शान्तमुपासीत मदात्मकम् अमान्यमत्सरो दक्षो निर्ममो दृढसौहृदः असत्वरोऽर्थजिज्ञासुरनसूयुरमोघवाक् जायापत्यगृहक्षेत्रस्वजनद्रविणादिषु उदासीनः समं पश्यन् सर्वेष्वर्थमिवात्मनः विलक्षणस्थूलसूक्ष्माद्देहादात्मेक्षितस्वदृक् यथाग्निर्दारुणो दाह्याद्दाहकोऽन्यः प्रकाशकः निरोधोत्पत्त्यणुबृहन्नानात्वं तत्कृतान् गुणान् अन्तः प्रविष्ट आधत्तयेवं देहगुणान् परः योऽसौ गुणैर्विरचितो देहोऽयं पुरुषस्य हि संसारस्तन्निबन्धोऽयं पुंसो विद्याच्छिदात्मनः तस्माज्जिज्ञासयात्मानमात्मस्थं केवलं परम् संगम्य निरसेदेतद्वस्तुबुद्धिं यथाक्रमम् आचार्योरनिराद्यः स्यादन्ते वास्युत्तरारणिः तत्सन्धानं प्रवचनं विद्यासन्धिः सुखावहः वैशारदी सातिविशुद्धबुद्धिर्धुनोति मायां गुणसम्प्रसूतां गुणांश्च सन्दह्य यदात्ममेतत्स्वयं च शाम्यत्यसमिद्यथाग्निः अथैषां कर्मकर्तॄणां भोक्तॄणां सुखदुःखयोः नानात्वमथ नित्यत्वं लोककालागमात्मना मन्यसे सर्वभावानां संस्थाह्यौत्पत्तिकी यथा तत्तदाकृतिभेदेन जायते भिद्यते च धीः एवमप्यङ्गसर्वेषां देहिनां देहयोगतः कालावयवतः सन्ति भावा जन्मादयो सकृत् अत्रापि कर्मणां कर्तुरस्वातन्त्र्यं च लक्ष्यते भोक्तुश्च दुःखसुखयोः कोऽन्वर्थो विवशं भजेत् न देहिनां सुखं किञ्चिद्विद्यते विदुषामपि तथा च दुःखं मूढानां वृथाहङ्करणं परम् यदि प्राप्तिं विघातं च जानन्ति सुखदुःखयोः तेऽप्यद्धा न विदुर्योगं मृत्युर्न प्रभवेद्यथा कोऽन्वर्थः सुखयत्येनं कामो वा मृत्युरन्तिके आघातं नीयमानस्य वध्यस्येव न तुष्टिदः श्रुतं च दृष्टवद्दुष्टं स्पर्धासूयात्ययव्ययैः बह्वन्तराय कामत्वात् कृषिवच्चापि निष्फलम् अन्तरायैरविहतो यदि धर्मस्वनुष्ठितः तेनापि निर्जितं स्थानं यथा गच्छति तच्छृणु इष्ट्वेह देवतायज्ञैस्वर्लोकं याति याज्ञिकः भुञ्जीत देववत्तत्र भोगान् दिव्यान् निजार्जितान् स्वपुण्योपचिते शुभ्रे विमान उपगीयते गन्धर्वैर्विहरन्मध्ये देवीनां हृद्यवेशधृक् स्त्रीभिः कामगयानेन किङ्किणीजालमालिना क्रीडन्न वेदात्मपातं सुराक्रीडेषु निर्वृतः तावत् प्रमोदते स्वर्गे यावत् पुण्यं समाप्यते क्षीणपुण्यः पतत्यर्वागनिच्छन् कालचालितः
यद्यधर्मरतः सङ्गादसतां वाजितेन्द्रियः कामात्मा कृपणो लुब्धस्त्रैणो भूतविहिंसकः पशूनविधिना लभ्य प्रेतभूतगणान्यजन् नरकानवशो जन्तुर्गत्वा यात्युल्बणं तमः कर्माणि दुःखोदर्काणि कुर्वन् देहेन तैः पुनः देहमा भजते तत्र किं सुखं मर्त्यधर्मिणः लोकानां लोकपालानां मद्भयं कल्पजीविनां ब्रह्मणोऽपि भयं मत्तो द्विपरार्धपरायुषः गुणासृजन्ति कर्माणि गुणोऽनुसृजते गुणान् जीवस्तु गुणसंयुक्तो भुङ्क्ते कर्मफलान्यसौ यावत् स्याद्गुणवैषम्यं तावन्नानात्वमात्मनः नानात्वमात्मनो यावत् पारतन्त्यन्तदैव हि यावदस्यास्वतन्त्रत्वं तावदीश्वरतो भयम् य एतत्समुपासीरंस्ते मुह्यन्ति शुचार्पिताः काल आत्मागमो लोकस्वभावो धर्म एव च इति मां बहुधा प्राहुर्गुणव्यतिकरे सति उद्धव उवाच गुणेषु वर्तमानोऽपि देहजेष्वनपावृतः गुणैर्न बध्यते देही बध्यते वा कथं विभो कथं वर्तेत विहरेत् कैर्वा ज्ञायेत लक्षणैः किं भुञ्जीतोत विसृजेच्छयीतासीतयाति वा एतदच्युत मे ब्रूहि प्रश्नं प्रश्नविदां वर नित्यमुक्तो नित्यबद्ध एक एवेति मे भ्रमः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे भगवदुद्धवसंवादे दशमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।